वेल्कम टू ईपीजी पाठशाला। ईपीजी पाठशालायाः कृते स्वागतं व्याहरामः। मम नाम जय रामकृष्णः इति तिरुपतिस्थ राष्ट्रीय संस्कृत विद्यापीठस्य व्याकरणविभागे आचार्योऽस्मि। अद्य नवानिक महाभाष्यस्य सप्तमे आह्निके आद्यन्तौ टकितौ इति सूत्रमाश्रित्य पाठः प्रचलिष्यति। अस्मिन् पाठे विचार्यमाणाः अंशाः सन्ति यथा आगमशब्दस्य निर्वचनं, नाम आगमो नाम कः, तत्र आगमशब्दस्य निर्वचनं यथा शास्त्रे उक्तं तदत्र विवर्यते। सूत्रे समास निर्देशात् अर्थग्रहणे संशयः तद्वारणं, नाम आद्यन्तौ इति द्वन्द्वसमासः। एवं टकितौ इति द्वन्द्वसमासः। तत्र आदिः कः भवति, अन्तः कः भवति इति निर्देशे अर्थग्रहणे तत्र संशयः भवति, एवं तद्वारणं च क्रियते। आगमविधानेन शब्दनित्यत्व शंका तद्वारणं। नित्याः शब्दाः इत्युच्यते, किन्तु आगमविधानेन शब्दानां नित्यत्वभङ्गः भवति इति शङ्का, तस्याः शङ्कायाः वारणम्। आदेशेषु इव आगमेष्वपि बुद्धविपरिणामः, तेन शब्दनित्यत्वस्य नास्ति भङ्गः इति तत्र उच्यते। एवं इदं सूत्रं स्थाने योगत्वस्य प्रत्ययपरत्वस्य च अपवादः भवति इति च अत्र निरूप्यते। भगवता पाणिनिना उपदिष्टेषु धातु प्रत्ययादिषु आगमोऽपि अन्यतमः। नाम भगवता पाणिनिना धातवः उपदिष्टाः, प्रत्ययाः उपदिष्टाः, आदेशाः उपदिष्टाः, एवं आगमाः अपि उपदिष्टाः। आङ् पूर्वकात् गमुल् गतौ इत्यस्मात् धातोः अच् प्रत्यये कृते अयम् आगम शब्दः सिद्ध्यति। आगमो नाम कः इत्युक्ते तत्र एवं निर्वचनं कृतम्। अन्यत्र विद्यमानस्तु यो वर्णः श्रूयतेऽधिकः आगम्यमानतुल्यत्वात् स आगम इति स्मृतः इति। आगम्यमानतुल्यत्वात् नाम यथा कश्चन नूतनतया आगच्छति तद्रीत्या यत्र धातौ वा प्रत्यये वा नूतनः कश्चन वर्णः आयाति चेत् स एव आगमः। यो वर्णः श्रूयतेऽधिकः इति। नाम पूर्वं यो धातुः, पूर्वं यः प्रत्ययः, तत्र अश्रूयमाणः यः वर्णः, एवं तत्र धातौ वा प्रत्यये वा तत्र नूतनतया अधिकतया श्रूयते चेत् स एव तत्र आगमः इत्युच्यते। यथा टु नदि समृद्धौ इति धातुः, तत्र धातु नद् इति वर्तते। नन्दति, नन्दतः, नन्दन्ति इत्यत्र पुनः नकारः तत्र श्रूयते। अतः यो वर्णः श्रूयतेऽधिकः सः आगमः इति। एवं रामाणाम् इत्यादौ पूर्वं राम आम् इत्येव आसीत्। नकारः नास्ति, कुतः राम इति प्रकृतिः, आम् इति प्रत्ययः। नकारः यो वर्णः श्रूयतेऽधिकः, अधिकतया श्रूयते इति हेतोः नुट्टु इदं भवति आगमस्य लक्षणम्। अन्यत्र विद्यमानस्तु यो वर्णः श्रूयतेऽधिकः आगम्यमानतुल्यत्वात् स आगम इति स्मृतः इति। एवं स्थिते आपिशलीयः श्लोकः अस्ति यथा आगमो अनुपघातेन विकारश्चोपमर्दनात् आदेशस्तु प्रसंगेन लोपः सर्वापकर्षणात्।
एकस्मिन्नेव श्लोके चतुर्णां लक्षणं प्रोक्तम्। आगमः नाम कीदृशः भवति इत्युक्ते अनुपघातेन प्रवर्तते इति। अनुपघातो नाम उपघातः नास्ति। नाम या प्रकृतिः वर्तते अथवा यः प्रत्ययः वर्तते, प्रकृतौ विद्यमानः एकोऽपि वर्णः आगमेन कारणेन तत्र न उपहन्यते, किन्तु नूतनतया आविर्भावः। एवं पूर्वोक्तया रीत्या प्रकृतौ वा भवतु प्रत्ययो भवतु अनुपघातेन इत्युक्ते प्रकृतौ यावन्तः वर्णाः प्रत्यये यावन्तः वर्णाः तत्र एकस्यापि वर्णस्य अनुपघातेन कारणेन आगमः इत्यभिधीयते। विकारश्चोपमर्दनात्, विकारः इत्युक्ते आदेशः। यथा सुधी उपासीत् स्थिते ईकारस्य निवृत्तौ यकारः उपमर्दनम् इत्युक्ते निवृत्तिः। ईकारस्य निवृत्त्या विकारः आदेशः भवति। एतावत् अत्र विकारणम् आदेशः इत्यर्थः। आदेशस्तु प्रसङ्गेन, अतः विकारः आदेशः इति प्रायेण उभयोः अर्थः समानः। लोपः सर्वापकर्षणात्, लोपः इत्युक्ते अस्य लोपो भवति इत्युक्ते यथा राजन्नशब्दात् सुप्रत्ययः हल्ङ्यादिसूत्रेण लोपः भवति इत्युक्ते विद्यमानस्य सम्पूर्णस्य निवृत्तिः इत्येवं रीत्या आगमस्य आदेशस्य एवं तत्र लोपस्य च लक्षणम् उक्तम्। अत एव नाम आगम्यमानुतुल्यत्वात् स आगम इति स्मृतः इत्युक्तत्वादेव लोके मित्रवदागमः शत्रुवदादेशः इत्येवं रीत्या व्यवहारः अस्ति। अयं च आगमः त्रिविधः भवति। कथम् इत्युक्ते आद्यवयवः, अन्तावयवः, अन्त्यादचः परः इति त्रिविधः। सम्प्रति आद्यन्तौ टकितौ इति सूत्रेण टकितौ आगमौ विधीयेते। इदं सूत्रं प्रथमाध्यायस्य प्रथमपादे 46तमं नाम अष्टाध्याय्यां प्रथमाध्यायस्य प्रथमपादे 46तमम्। अत्र आदिश्च अन्तश्च आद्यन्तौ इति द्वन्द्वसमासः। एवं टश्च कश्च टकौ टकौ इतौ ययोः तौ टकितौ इति द्वन्द्वगर्भितबहुव्रीहि समासः। एतावता प्रकृतसूत्रे द्विविधौ आगमौ, टित् आगमः कित् आगमश्च। इदानीं यथासङ्ख्यमनुदेशः समानाम् इति सूत्रानुसारेण किञ्च अन्यद् तत्र वक्तव्यं। टकितौ इत्यत्र द्वन्द्वान्ते श्रूयमाणं प्रत्येकमविसम्बध्यते इति न्यायेन टकितौ इत्यत्र इत् पदार्थः टकारेऽप्यन्वेति एवं ककारेऽप्यन्वेति नाम टित् कित् इत्यर्थः। नाम इदानीं पुनः यथासङ्ख्यमनुदेशः समानः इति सूत्रानुसारेण आद्यन्तौ टकितौ नाम आदिः टित् भवति, एवं कित् भवति अन्तः इति। अत्र टितः उदाहरणं भवति ह्रस्वनद्यापो नुट्। उदाहरणं रामाणां। राम इति प्रातिपदिकं, तस्मात् प्रातिपदिका षष्ठी विभक्ति बहुवचने सोजसमोट् इत्यादिना सूत्रेण आम् प्रत्ययः। राम आम् इति स्थिते ह्रस्वनद्यापो नुट् इति सूत्रेण नुट् आगमः। अत्र उकार टकारयोः अनुबन्धलोपः नाम टकारस्य हलन्त्यमिति सूत्रेण संज्ञा तस्य लोप इति लोपः। उपदेशे अजननाथिकसूत्रेण उकारस्य संज्ञा तस्य लोप इति लोपे न मात्रं तिष्ठति। अयन् कीदृशः अस्ति? टित् अस्ति, नुट् टिद् अस्ति। अतः प्रकृतसूत्रानुसारेण आद्यवयवो भवति। कस्य आद्यवयवः? प्रत्ययस्य। कथं?
ह्रस्वान्तात् नद्यन्तात् आबन्ताच्च पारस्य आमः सुडित्युक्तम्। अतः आम् प्रत्ययः यः अस्ति तस्य आद्यैतेन नकारे कृते राम नाम। इदानीं नामि इति सूत्रेण अकारस्य दीर्घे अट्कुप् वाङ्नुं व्यवायेपि इति सूत्रेण नकारस्य स्थाने णत्वे च रामाणाम् इति टितः इदमुदाहरणम्। एवं कितः उदाहरणं भवति छे च। वृक्षच्छाया इति रूपम्। वृक्षस्य छाया इत्यर्थे वृक्ष षष्ठी तत्पुरुषसमासः। वृक्ष छाया इति स्थिते छे च ह्रस्वस्य नाम वृक्ष इत्यत्र षकारोत्तरवर्तीयः अकारः श्रूयते सः ह्रस्वः। तस्य छे परे छाया इत्यत्र छकारः परः अस्ति इति हेतोः अनेन सूत्रेण तुक् आगमः विधीयते। तुक् आगमे उकार ककारयोः अनुबन्धलोपः। पूर्वोक्तया रीत्या हलन्त्यपि सूत्रेण ककारस्य संज्ञा, उपदेशे अजननसूत्रेण उकारस्य संज्ञा, तस्य लोपः इति उभयोर्लोपः। इदानीम् अयम् आगमः कित् भवति। कुतः तुक् इत्यत्र ककारस्य संज्ञा इति हेतोः अयम् आगमः तुगागमः। कित्वात् कुत्र भवति इत्युक्ते आद्यन्तौ टगद इति सूत्रानुसारेण अन्तावयो भवति। कस्य अन्तावयः भवति इति चेत् ह्रस्वस्य छे परे इत्युक्ते नाम पूर्वं विद्यमानं यत् पदं तत्र अकारस्य अन्तावयो भवति। तथा च वृक्षत् छाया इति स्थिते स्तोश्चुनाश्चुः इति सूत्रेण तकारस्य स्थाने च्युत्वेन चकारादेशे वृक्षच छाया वृक्षच्छाया इति स्थूलतः अस्य सूत्रस्य व्याख्यानं। सम्प्रति महाभाष्यरीत्या अत्र विचारः क्रियते। इदानीम् आरम्भे एव भाष्ये शङ्का कृता यथा समासनिर्देशोऽयं तत्र न ज्ञायते कः आदिः कः अन्तः इति। तद्यथा अजाविधनौ देवदत्तयज्ञदत्तौ इत्युक्ते तत्र न ज्ञायते कस्य अजाः धनं कस्य अवयः इति। आशयः स्पष्टः अस्ति। कथमित्युक्ते अजाविधनौ देवदत्तयज्ञदत्तौ इत्येकं वाक्यं। नाम अजाश्च अवयश्च अजावयः। अजावयः धनं ययोः तौ अजाविधनौ इति तत्र विग्रहः। कौ तौ देवदत्तयज्ञदत्तौ। नाम एकस्तु अजधनः अपरस्तु अविधनः अनयोर्द्वयोर्मध्ये। इदानीं न ज्ञायते किं देवदत्तः अजधनो वा यज्ञदत्तः अजधनो वा। एवं देवदत्तः अविधनो वा एवं यज्ञदत्तः अविधनो वा इति वक्तुं न शक्यते। कुतः इत्युक्ते समासनिर्देशोऽयम् इत्युक्तम्। अतः कस्य अजाः धनं कस्य वयः इत्युक्ते यथा तत्र ज्ञानं न भवति तद्रीत्या आद्यन्तौ टकितौ इत्युक्तेपि कः आदिः भवति। सत्यं टकितौ आद्यन्तौ भवतः नाम कित् आद्यवयवः टित् अन्तावयवः इत्यपि वक्तुं शक्येत वा इति संदिग्धमिदं भवति इति भाष्ये शङ्का कृता। नंबर 5 समाधानमुक्तं। भोः तव प्रश्नः समीचीनेव। लौकिकदृष्टान्तः एवं रीत्या अस्ति। अजाविधनौ देवदत्तयज्ञदत्तौ इत्युक्ते कस्य अवयः धनं कस्य च न ज्ञायते इति सत्यं। यद्यपि तावत् लोके एष दृष्टान्तः अस्ति किन्तु दृष्टान्तस्यापि पुरुषारम्भः निवर्तको भवति इति। अयं लौकिकदृष्टान्तः अस्ति किन्तु एनं लौकिकं दृष्टान्तं नाम एनं लौकिकदृष्टान्तं बाधित्वा पुरुषारम्भः कश्चन अत्र वर्तते।
कोऽसौ पुरुषः कः आरम्भः इति चेत् अत्र पुरुषः इत्युक्ते अष्टाध्याय्याः वक्ता रचयिता प्रणेता भगवान् पाणिनिः। अस्ति वा इह कश्चित् पुरुषारम्भः नाम अत्र एतत् सूत्रविषये पुरुषारम्भः कोऽपि अस्ति वा इति चेत् नाम लौकिकन्यायेन प्राप्तः यो दोषः तद्दोषपरिहारार्थबोधकः पुरुषारम्भः कोऽपि अस्ति वा इति चेत् अस्ति इत्याह। कः इति चेत् सङ्ख्यातानुदेशो नाम यथा सङ्ख्यमनुदेशः समानाम् इति। यथा एचो अयवायावः इत्युक्ते ए ओ ऐ औ इति चतुर्णां स्थाने क्रमेण यथा अयु अव् आयु आव् इत्यादेशाः भवन्ति तद्वत् प्रकृतेऽपि अजाविधनौ देवदत्तयज्ञदत्तौ इति लौकिकन्यायं बाधित्वा यथासङ्ख्यमनुदेशसमानसूत्रानुसारेण आद्यन्तौ टकितौ नाम आदिः इति एकः अन्तः इति अपरः टित् इति एकः कित् इत्येकः अतः उभयोः समसङ्ख्यत्वात् आद्यवयवः टित् भवति कित् अन्तावयवः भवति इति हेतोः लौकिकदृष्टान्तस्य निवर्तकः अयं पुरुषारम्भो भवति इति हेतोः अत्र भवदुक्तः दोषः नास्ति इति अयं दोषः वारितः। तदनन्तरम् आगमवादिनं प्रति आदेशवादी पृच्छति कौ पुनः टकितौ आद्यन्तौ भवतः इति। नाम टित् आद्यवयवः कित् अन्तावयवः इत्युक्तं। कौ नाम द्वौ धातु वा द्वौ प्रत्ययौ वा द्वौ आदेशौ वा इति चेत् आगमौ इत्याह। यतोहि सूत्रे आगमशब्दः न श्रूयते अतः आगमौ टकितौ नाम टित् यः आगमः किद् यः आगमः सः आद्यन्तः अन्तावयः भवति इति। युक्तं पुनः यत् नित्येषु आगमशासनं स्यात् न नित्येषु नाम शब्देषु कूटस्थैः अविचालिभिः वर्णैः भवितव्यम् अनपायोपजनविकारिभिः आगमश्च नाम अपूर्वः शब्दोपजनः। अतः आगम स्वीकारः यदा शास्त्रे अस्ति अवश्यं शब्दनित्यत्वस्य भङ्ग एव इति। अस्य एवमाशयः अवयवविशेषवाचिनौ आद्यन्तशब्दौ अतः टकितौ नाम आद्यन्तावेव। अतः अवयवः इत्युक्ते आगम एव भवति। वैयाकरणमते शब्दाः नित्याः नाम कूटस्थाः नाम अविनाशिनः अविचालिनः देशान्तरप्राप्तिरहिताः इति। एवं स्थिते अत्र अनपायोपजनविकारिभिः इति वर्तते। अपायः नाम लोपः इत्यर्थः। उपजनः इत्युक्ते अपूर्वशब्दोत्पत्तिः। अपायः नाम पूर्वं स्थितस्य कस्यचित् वर्णस्य निवृत्तिः। उपजनः नाम अपूर्वस्य कश्चन शब्दस्य नूतनतया उत्पत्तिः। विकारः नाम आदेशः। इदानीम् अनपायोपजनविकारिभिः इत्यत्र एवं विग्रहः कर्तव्यः अपायश्च उपजनश्च विकारश्च अपायोपजनविकाराः। अपायोपजनविकाराः एषु सन्ति इति अपायोपजनविकारिणः नाम अत इनि ठनौ इति सूत्रेण तत्र इन् प्रत्ययः क्रियते यथा गुणी गुणिनौ गुणिनः इति। तदनन्तरं न
ಅಪಾಯೋಪಜನವಿಕಾರಿಣಃ ಅನಪಾಯೋಪಜನವಿಕಾರಿಣಃ ಇತ್ಯೇವಂ ರೀತ್ಯ ದ್ವಂದ್ವಗರ್ಭಿತ ತದ್ಧಿತವೃತ್ತಿಗರ್ಭಿತ ನೈತತ್ಪುರುಷ ಸಮಾಸಃ ಅತ್ರ ಭವತಿ ಅನಪಾಯೋಪಜನವಿಕಾರಿಣಃ ಇತಿ ಶಬ್ದೆ. ಇದಾನೀಂ ದ್ವಂದ್ವಾದೌ ಶ್ರೂಯಮಾಣಂ ಪದಂ ಪ್ರತ್ಯೇಕಮಭಿಸಂಬಧ್ಯತೆ ಇತ್ಯಪಿ ಕಶ್ಚಿನ್ ನ್ಯಾಯಃ. ದ್ವಂದ್ವಾಂತೆ ಶ್ರೂಯಮಾಣಂ ಪದಂ ಪ್ರತ್ಯೇಕಮಭಿಸಂಬಧ್ಯತೆ ಇತಿ ಯಥಾ ಏವಂ ದ್ವಂದ್ವಾದೌ ಶ್ರೂಯಮಾಣಂ ಪದಂ ಪ್ರತ್ಯೇಕಮಭಿಸಂಬಧ್ಯತೆ ತಥಾ ಚ ನೈ ದ್ವಂದ್ವಾದೌ ಶ್ರೂಯತೆ ತತ್ರ ಅಪಾಯೇ ಅಪಾಯ ಶಬ್ದಾರ್ಥೆ ಉಪಜನ ಶಬ್ದಾರ್ಥೆ ವಿಕಾರ ಶಬ್ದಾರ್ಥೆ ಚ ಅನ್ವಯಃ ತಥಾ ಚ ಅನಪಾಯಃ ಅನುಪಜನಃ ಅವಿಕಾರಃ ಇತ್ಯರ್ಥೋ ಲಭ್ಯತೆ. ನಾಮ ಲೋಪರಹಿತಃ ಅಪೂರ್ವ ಶಬ್ದೋತ್ಪತ್ತಿರಹಿತಃ ಆದೇಶರಹಿತಃ ಯಃ ಭವತಿ ಸಹ ಏವ ನಿತ್ಯಃ ಶಬ್ದಃ ಇತಿ. ಏವಂಚ ನಿತ್ಯೇಷು ಶಬ್ದೇಷು ಲೋಪಾದಿ ವಿಧಾನಂ ನ ಭವೇದೇವ. ಅತಃ ಪ್ರಕೃತಸೂತ್ರೇಣ ಆಗಮ ವಿಧಾನಂ ಕ್ರಿಯತೆ. ಆಗಮ ವಿಧಾನಂ ಕಥಂ ವಾ ಸಂಗಚ್ಛತೆ ಇತಿ ಶಂಕಿತುಃ ಅಯಂ ಆಶಯಃ. ತದುಪರಿ ಸತ್ಯಂ ಭೋಃ ಭವತಾ ತು ಪ್ರಶ್ನಃ ಕ್ರಿಯತೆ ಆಗಮಾನಾಂ ಅಂಗೀಕಾರೆ ಶಬ್ದನಿತ್ಯತ್ವಸ್ಯ ಭಂಗಃ ಇತಿ ಅಥ ಯುಕ್ತಂ ಯತ್ ನಿತ್ಯೇಷು ಶಬ್ದೇಷು ಆದೇಶಾಃ ಸ್ಯುಃ ಬಾಢಂ ಯುಕ್ತಂ. ನಾಮ ಸಹ ಶಂಕತೆ ಭವತು ಆಗಮಾನಾಂ ವಿಷಯೇ ಶಬ್ದನಿತ್ಯತ್ವಸ್ಯ ಭಂಗಃ ಅಸ್ತಿ ವಾ ನ ವಾ ಇತಿ ಆಲೋಚಯಾಮಃ. ಇದಾನಿಂ ಆದೇಶಾನಾಂ ವಿಷಯೇ ತು ತತ್ರಾಪಿ एवमेव किल. नाम स्थितस्य कस्यचिद् वर्णस्य स्थाने तन्निवृत्तिपूर्वकम् अन्यः वर्णः आयाति इत्युक्ते नित्यत्वस्य भंग एव किल. अतः अथ युक्तं यत् नित्येषु शब्देषु आदेशाः स्युः चेत् समाधत्ते बाढं युक्तं. शब्दान्तरैर्यः भवितव्यं. तत्र शब्दान्तरात् शब्दान्तरस्य प्रतिपत्तिर्युक्ता तर्हि आदेशाः इमे भविष्यन्ति अरागमकानां सागमक आदेशाः इति भाष्यपङ्क्तयः. अत्र एवमाशयः प्रतिबन्ध्या प्रश्नः क्रियते. प्रतिबन्ध्या प्रश्नः नाम कश्चन प्रश्नः भवति. तस्य प्रश्नो नाम आक्षेपः इति चिन्तयामः. तस्य आक्षेपस्य झटिति समाधानम् अनुक्त्वा पुनः आक्षेपेणैव नाम अन्येन आक्षेपेणैव समाधानम् उच्यते चेत् तत्र प्रतिबन्ध्या समाधानं प्रतिबन्ध्या प्रश्नः इत्यर्थः. तद्वद् अत्रापि नाम शब्दानां नित्यत्वभङ्गभिया आगमेषु भवता आक्षेपः क्रियते. आदेशानां विषये अयं दोषः अस्ति. नाम शब्दनित्यत्वस्य भङ्गः अस्ति एव. तत्रापि स्थानिनः निवृत्तिः अस्ति. नाम सुधी उपासी इत्यत्र इकः स्थाने यण् स्यात् इत्युक्ते इकः निवृत्तिर्भवति. निवृत्तिर्भवति इत्युक्ते शब्दनित्यत्वस्य भङ्ग एव इति चेत् तत्र समाधानमुक्तं बाढं युक्तं. नाम आदेशानां विषये तु कोऽपि दोषः नास्ति इति. अत्र बाढं नाम अत्यन्तम् इत्यर्थः. बाढमिति बाहुप्रयत्ने इति धातुः. बाहुप्रयत्ने ऋकारस्य संज्ञा निष्ठा इति सूत्रेण क्तप्रत्ययः बाहुत इति स्थिते. अत्र वस्तुतः इडागमः प्राप्तः. आर्धधातुकस्य ड्वलादि इति सूत्रेण इडागमः प्राप्तः. किन्तु क्षुब्धस्वान्तध्वान्त इत्यादिना सूत्रेण निपातनात् सह इड् वार्यते. यदा इड् वार्यते बाहुत होढः हस्य स्थाने ढादेशः. बाढत झषस्ततोर्धोधः तकारस्य स्थाने धकारः. बाढध ष्टुनाष्टु इति सूत्रेण धकारस्य स्थाने ष्टुत्वेन ढकारः. बाढ ढ ढोढे लोप इति सूत्रेण
ढकारस्लोपे बाढम् इत्युक्ते अत्यन्तम् इत्यर्थः। बाढं युक्तं नाम आदेशानां विषये तु शब्दनित्यत्वस्य भङ्गः नास्त्येव इति। अत्र अमरकोशः तीव्रैकान्तनितान्तानि गाढबाढदृढानि च इति। अनया रीत्या आदेशानां विषये इव तर्हि आदेशानां विषये यथा शब्दनित्यत्वस्य भङ्गः नास्ति तर्हि आगमविषयेपि शब्दनित्यत्वस्य भङ्गः नास्ति। आगमानाम् आदेशत्वम् अङ्गीक्रियते, आदेशानां विषये दोषः नास्ति इत्युक्तं। तर्हि आगमाः अपि आदेशाः भवन्ति। इदं तु श्रोतुं किञ्चित् विचित्रायते। आगमाः कथमादेशाः भवन्ति इत्युक्ते आगमेष्वपि आदेशत्वव्यवहारः क्रियते। किमर्थं क्रियते? शब्दनित्यत्वभङ्गनिवृत्तये। अत एव उक्तं घुसंज्ञासूत्रे भाष्ये सर्वे सर्वपदादेशाः दाक्षीपुत्रस्य पाणिनेः एकदेशविकारैः नित्यत्वं नोपपद्यते इति। अत्र दाक्षीपुत्रस्य पाणिनेः मते सर्वेपि सर्वेषां स्थाने आदेशाः भवन्ति एकदेशविकारैः। नाम अस्य वर्णस्य लोपो भवति, अस्य वर्णस्य स्थाने अयमादेशः आगतः इत्युक्ते नित्यत्वं नोपपद्यते। अतएव शब्दनित्यत्वस्य भङ्गनिवृत्तये एव भगवता पतञ्जलिना इदमुक्तं सर्वे सर्वपदादेशाः दाक्षीपुत्रस्य पाणिनेः एकदेशविकारैः नित्यत्वं नोपपद्यते। अत्र सर्वे इत्युक्तं। सर्वे नाम यथा आदेशादयः भवन्ति आगमाः अपि इत्यर्थः। एतावत् किं जातं? एध ऊर्ध्वौ इति धातुः अस्ति। तस्मात् धातोः तव्यत्तव्या अनीयरः इति सूत्रेण तव्यप्रत्ययः विधीयते भावे। एध तव्य इति वर्तते। आर्धधातुकसिड्वलादि इति सूत्रेण ईडागमः भवति इत्युक्ते कोऽर्थः इति चेत् एधु तव्य इत्यत्र तव्या इत्यस्य स्थाने इतव्या इत्यादेशः भवति। सर्वे सर्वपदादेशाः। अनया रीत्या आगमेष्वपि आदेशत्वातिदेशेन शब्दनित्यत्वस्य भङ्गः वारितः। तत् कथम् इति चेत् संज्ञाधिकारोऽयम् आद्यन्तौ च संकीर्त्येते टकारककारौ इतौ उदाह्रियेते। तत्र आद्यन्तयोः टकारककारौ इतौ संज्ञे भविष्यतः। तत्र आर्धधातुकस्येड्वलादेः इत्युपस्थितमिदं भवति आदिः इति। तेन इकारादिरादेशो भविष्यति। अत्र अस्य आशयः कः इति चेत् विव्रियते। अनागमकानां सागमका आदेशाः इत्यस्य आशयः घुसंज्ञासूत्रे भाष्ये उक्त एव इति पूर्वमुक्तं। किन्तु तम् आशयं नाम भाष्यकाराणाम् आशयं विस्मृत्य तत् कथम् इति नाम आगमानाम् आदेशत्वं कथम् इति प्रश्नः कृतः। तदानीम् एकदेशिना किं कृतमित्युक्ते आद्यन्तौ टकितौ इति सूत्रं संज्ञासूत्रत्वेन वर्णयति। वस्तुतः इदं सूत्रं परिभाषासूत्रत्वेन प्रसिद्धं, किन्तु इदमपि सूत्रं संज्ञासूत्रं भवति इति एकदेशे वदति। संज्ञाधिकारोऽयम् इत्यादि। कथं संज्ञा इत्युक्ते स वदति यथा आकार ऐकार औकाराणां वृद्धिः इति संज्ञा, अकार एकार ओकाराणां गुणः इति संज्ञा, क्तप्रत्ययस्य क्तौर्त् प्रत्ययस्य च निष्ठा इति संज्ञा। एवम् आदिः
इति यो अर्थः तत्र ट इति संज्ञा ट संज्ञा एवं अन्त्यः इति वर्तते यत्र तत्र क इति संज्ञा अतः अष्टाध्याय्यां यत्र कुत्रापि ट इति श्रूयते चेत् आद्यत्वस्य इयं संज्ञा एवं यत्र कुत्रापि अष्टाध्याय्यां सूत्रेषु क इति संज्ञा तत्र कु इति वर्णः दृश्यते चेत् क नाम अन्त्यस्य संज्ञा इति यथा आर्धधातुकसिड्वलादेः इति वर्तते इट् नाम इकारः आद्यवयवो भवति अत्र किञ्चित् जागृतिविलोक्यतां ट नाम आद्यवयवस्य संज्ञा इत्युक्तम् एवं छेचा इति सूत्रेण तुक् विधीयते तुक् नाम ककारः अत्र श्रूयते क इत्युक्ते कस्य संज्ञा अन्तावयवः इति एतावता इट् इत्युक्ते आद्यवयवत्वम् इति तुक् इत्युक्ते नाम ककारेण अन्तावयवत्वम् इति लभ्यते यथा वृद्ध्यादिषु संज्ञासु पूर्वमुक्तं तद्वत् तदुपरि भोः इदं संज्ञासूत्रं कथं भवति एतावदिह सूत्रं कथं पुनरेतासूत्रेण इकारादिः आदेशो लभ्यः सूत्रं कथं वर्तते आर्धधातुकस्य इट् वलादेः नाम टकारः अत्र आदेशो भवति इति कथं लभ्यते इति चेत् लभ्य इत्याह लभ्यते एव कथम् इति चेत् बहुव्रीः निर्देशात् बहुव्रीः निर्देशोऽयं नाम आर्धधातुकसिड्वलादेः इति सूत्रे इट् इति यः शब्दः वर्तते वैचित्र्यमत्र इट् इति बहुव्रीः समासः इति कथम् इट् इत्यत्र यथा पीतम् अम्बरं यस्यासः पीताम्बरः बहुव्रीः समासो भवति अत्रापि इट् इत्युक्ते इकारः ट आदिः यस्य सः इट् इत्येवं रीत्या उच्यते एवं पूर्वोक्तया रीत्या तुकु इत्यत्रापि एवमेव ककारः अन्तः यस्य सः इत्येवं रीत्या उच्यते इति सत्यं भोः इट् इत्यत्र वक्तुं शक्यते यद्यपि तावत् अत्र एतत् शक्यते वक्तुं कुत्र आर्धधातुकसिड्वलादेः तुक् आगमादिषु वक्तुं शक्यते नाम नुडागमः इत्यादिषु किन्तु इह तु कथं लुङ् लङ् लृङ् षडुदात्तः इति अत्र अभवत् अभूत् अभविष्यत् इत्येवं लुङ् लकारे लङ् लकारे लृङ् लकारे च धातोः प्राक् अडागम विधायकं सूत्रं यथा अभवत् अभूत् अभविष्यत् भवता किमुक्तं ट इति श्रूयते चेत् आद्यवयवः भवति कथं भवति इत्युक्ते बहुव्रीः निर्देशात् इट् इत्यादौ नुट् इत्यादौ दोषः नास्ति किन्तु प्रकृतसूत्रे लुङ् लङ् लृङ् षडुदात्तः इति सूत्रे दोषः अस्ति कथम् इत्युक्ते सूत्रकाराणाम् अत्र आशयः कः इत्युक्ते भूधातोः अट् आगमः भवति स च अट् उदात्तः भवति इति अडागमे यः अकारः अस्ति तस्य अकारस्य उदात्तत्वम् इष्टम् सूत्रकारणं किन्तु भौदुक्तरीत्या कथमायाति इत्युक्ते अट् इति वर्तते अकारः ट आदिः यस्य सः इत्युक्ते यस्य अन्यपदार्थः कः भवति धातुः भूधातुर्भवति पच धातुर्भवति एवं सर्वे धातवः अतः तत्र धातूनाम् उदात्तत्वं प्राप्नोति नाम धातूनाम् आद्युदात्तत्वं प्राप्नोति न तु आगमः यः अस्ति तस्य आद्युदात्तत्वं न प्राप्नोति इति महान् आक्षेपः अत्र शङ्कितः लुङ् लङ् लृङ् षडुदात्तः इति हेतु कथं यत्र अशक्यम् उदात्तग्रहणेन अकारः विशेषयितुं पाणिनेः आशयः कः अस्ति अट् आगमे यः अकारः अस्ति तस्य उदात्तत्वम् इष्टं किन्तु भौतिकरीत्या तु तत्र को दोषः
अंगस्य उदात्तत्वं प्रसज्येत नाम यस्य धातोः अर्थात् यस्य अंगस्य आगमः अयम् आगमः विधीयते तस्य अंगस्य अर्थात् तस्य धातोः आद्युदात्तत्वं स्यात् तत्तु न इष्टं किल इति आक्षेपः। तदानीम् आक्षेपस्य समाधानमुच्यते नैष दोषः त्रिपदोऽयं बहुव्रीहिः तत्र वाक्ये एव उदात्तग्रहणेन अकारो विशेष्यते अकारः उदात्तः आदिः यस्य इति। नाम भवता कुत्र आक्षेपः उक्तः लुङ् लङ् ऋङ् ष्वडुदात्तः इति। अत्र त्रिपदोऽयं बहुव्रीहिः इति। पूर्वं तु अट् इत्यत्र इट् इत्यत्र द्विपद बहुव्रीहिः अत्र तु तथा न त्रिपदोऽयं बहुव्रीहि। कथमित्युक्ते सूत्रं कथमस्ति लुङ् लङ् ऋङ् ष्वडुदात्तः नाम वैचित्र्यमिदं विचित्रतया एवं वदति अडुदात्तः इति वर्तते अकारः उदात्तः ट नाम आदिः यस्य इत्येवं रीत्या अडुदात्तः इत्यत्र टकारस्य किञ्चित् इतस्ततः कृत्वा आकारस्यैव उदात्तत्वं भवति न तु अङ्गस्य अतः दोषः नास्ति इति। सत्यं भोः यत्र तर्हि अनुवृत्त्या एतद्भवति अत्र किञ्चित् जागृत्या विलोकनीयं लुङ् लङ् ऋङ् ष्वडुदात्तः इति सूत्रे अडुदात्तः इति अड् उदात्तः इति त्रीण्यपि पदानि एकत्रैव सन्ति इति हेतोः त्रिपदबहुव्रीहिः इति वक्तुं शक्यते। किन्तु एतदनन्तरं सूत्रं वर्तते आडजादीनाम् इति। तत्रापि तत्र अनुवर्तनीयं भवति। कथम् अनुवर्तनीयं भवति इत्युक्ते उदात्तग्रहणं तत्र अनुवर्तनीयं। किन्तु इदानीं यदा भवद्भिः त्रिपदबहुव्रीहिः कृतः अकारस्यैव उदात्तत्वं स्यात् आडजादीनामिति सूत्रेण अजादिषु धातुषु लुङ् लङ् ऋङ्क्षु यः आट् आगमः उक्तः तत्र तु न स्यात्। कुतः त्रिपदबहुव्रीहिः पूर्वतने सूत्रे अत्र तु केवलम् आट् इति वर्तते तत्र तु अडुदात्तः अकारः टकारः उदात्तः अस्ति इति हेतोः तत्र युज्यते। अत्र कथं यत्र तर्हि अनुवृत्त्या एतद्भवति आडजादीनाम् इति तत्र कथम् इति चेत् वक्ष्यते तत् अजादीनाम् अटा सिद्धं। भोः वस्तुतः आडजादीनामिति सूत्रं भाष्ये प्रत्याख्यातम्। यत्र यत्र आड् विधीयते तत्र सर्वत्रापि अटा एव अभीष्टं सर्वं कार्यं सिद्ध्यति इति। अतः यदा इदं सूत्रं प्रत्याख्यातं तर्हि अस्य आक्षेपस्य प्रसङ्ग एव नास्ति इत्युक्तम्। इदमेकं समाधानं जातम्। अथवा यत्तावत् अयं सामान्येन उपदेष्टुं शक्नोति तत् तावदुपदिश्यति प्रकृतिं ततः पश्चात् इकारं तेन अयं विशेषेण शब्दान्तरं समुदायं प्रतिपद्यते तद्यथा खदिरबुर्बुरयोः खदिरबुर्बुरौ गौरकाण्डौ सूक्ष्मवर्णौ ततः पश्चादाह कंकटवान् खदिरः इति तेन असौ विशेषेण द्रव्यान्तरं समुदायं प्रतिपद्यते इति भाष्यम्। अस्य एवम् आशयः अस्ति इदं संज्ञासु पूर्वमुक्तम् इदं संज्ञासूत्रमिति धिया एकदेशना एतावता व्याख्यातं सम्प्रति तत् त्यज्यते। यद्यपि तत्र दोषः प्राप्तः कथञ्चित् समाधानं किमप्युक्तं नाम त्रिपदबहुव्रीहि इत्यादिकं तत्र उक्तं किन्तु अत्र असन्तुष्यन् भाष्यकारः अस्य परिभाषात्वमेव आश्रित्य समाधत्ते सिद्धान्तेन। कथम् अथवा इत्युक्ते परिभाषात्वेन आगमपक्षेपि आगमेषु संज्ञात्वमाश्रित्य उक्तं नैव परिभाषात्वेनापि
स्वीक्रियमाणे दोषः नास्ति। अयम् इत्युक्ते भगवान् पाणिनिः। तावत् नाम भाष्ये तावत् नाम आदौ प्रकृतिं नाम आगमरहितं तव्यप्रत्ययम् उपदिशति। यथा भूधातोः अथवा एतद्धातोः तव्यप्रत्ययः इति आगमरहितः अयं तव्यप्रत्ययः। ततः पश्चात् तव्यप्रत्यय उपदेशात् परम् इकारम् ईडागमम् उपदिशति नाम आर्धधातुकस्य ड्वलादेः। एवम् आगमे उपदिष्टे सति शब्दान्तरं नाम जागृतविलोक्यतां पूर्वं तव्या इत्यासीत्, इदानीं तु इडागमे कृते सति इतव्या इति शब्दः श्रूयते। शब्दान्तरम् इत्युक्ते तव्याद्यपेक्षया भिन्नं शब्दान्तरम्, अन्यः शब्दान्तरं। समुदायं, तत्र समुदायो नाम इडागमसहितः तव्यप्रत्ययः इत्यर्थः। एतावत् समुदाय नाम इतव्यादिरूपं प्रतिपद्यते, नाम तव्य इति बुद्धिनिवर्तनेन नूतनां बुद्धिम् आप्नोति। अत्र दृष्टान्तः उक्तः खदिरादिः दृष्टान्तः। कथं? खदिर्बुर्बुरौ इत्युक्तं, नाम खदिर्बुर्बुरौ काण्डौ इत्युक्तम्। अत्र खदिरादिः दृष्टान्तः। पूर्वं खदिरस्य किं लक्षणं बुर्बुरस्य किं लक्षणम् इत्युक्ते उभयोर्मिलित्वा एकं साधारणं लक्षणमुक्तम्। अनन्तरं खदिरस्य अन्यत् पृथक् लक्षणमुक्तं व्यावृत्त्यर्थं। तद्रीत्या बुद्धिविपरिणामः। पूर्वं या सामान्यबुद्धिरासीत् सा सामान्यबुद्धिः निवृत्ता नूतना बुद्धिरागता, यथा खदिर्बुर्बुरयोः इत्यत्र तद्वत् प्रकृतापि। अतः सर्वत्र तव्यबुद्धौ प्राप्तौ, यथा गन्तव्यम् इत्यत्र तव्यप्रत्ययः अस्ति, अतः सर्वत्र तव्यबुद्धौ प्राप्तौ एधितव्यं भवितव्यम् इत्यत्र इतव्यबुद्धिः कर्तव्या इति बुद्धिविपरिणाम एव अत्र भवति इति। अथवा पुनः अन्यदेव समाधानम्। एतया आनुपूर्व्या अयं शब्दान्तरम् उपदिशति प्रकृतिं, ततः वलाद्यार्धधातुकं, ततः पश्चादिकारं यस्मिन् तस्य आगमबुद्धिर्भवति इति। एतया आनुपूर्व्या इत्युक्ते वक्ष्यमाणया आनुपूर्व्या अयं पूर्वोक्तरीत्या भगवान् पाणिनिः शब्दान्तरम् इत्युक्ते बोधकशब्दापेक्षया भिन्नं रेखागवयस्थानीयं शब्दम् उपदिशति प्रतिपादयति। नाम रेखागवयनयः इत्युक्ते गवयः इति कथं भवति इत्युक्ते रेखया लिखति, अयमेव गवयः इत्युच्यते इति। तद्रीत्या नाम बुद्धिविपरिणामः तत्रापि यथा रेखागवयनयः इत्युच्यते। यस्मिन् शब्दे आगमबुद्धिर्भवति तथा उपदिशति। तत्र आगमबुद्धौ सत्यामपि शब्दनित्यत्वस्य हानिः नास्ति। कुतः? केवलं बुद्धिविपरिणामः इत्येव हेतोः। अतः यत्र कुत्रापि आदेशेषु वा आगमेषु वा लोपेषु वा सुधी उपासि इत्यत्र ईकारः गच्छति निवर्तते, तस्य स्थाने यकारः आगच्छति प्रवर्तते इत्येवं रीत्या अर्थः न। सुधी उपास्यः इति बुद्धौ कर्तव्यायां शुद्ध्युपास्य इति बुद्धिः कर्तव्या। नाम यण् रहितबुद्धौ कर्तव्यायां यण् सहितबुद्धिः कर्तव्या इति। एवमेव आगमविषयेपि राम आम् इति बुद्धौ कर्तव्यायां रामाणाम् इति बुद्धिः कर्तव्या इति। नाम अनागमे आगमबुद्धिः। एतावता आगमांशे शब्दनित्यत्वस्य हानिः इति या शङ्का कृता तस्याः शङ्कायाः निवृत्तिः सम्पन्ना। अत्र पुनः शङ्का निवृत्तिः। का शङ्का इत्युक्ते विलक्षणा एषा शङ्का। तकितोराद्यन्तविधाने प्रत्ययविधौ प्रतिषेधो वक्तव्यः, प्रत्ययः आदिरन्तो वा मा भूत् चरेष्टः आतोनुपसर्गेकः इति आक्षेपः अयम्। नाम
ಭವತಾ ಕಿಮುಕ್ತಂ ಆದ್ಯಂತೌ ಟಕಿತವಿದ ಸೂತ್ರಾನುಸಾರೇಣ ಟಿತ್ ಆದ್ಯವಯವೋ ಭವತಿ ಕಿತ್ ಅಂತಾವಯವೋ ಭವತಿ. ಉದಾಹರಣಾರ್ಥಂ ರಾಮಾಣಾಂ ವೃಕ್ಷಚ್ಛಾಯೆ ಇತ್ಯಾದಿಕಂ ಜಾತಂ. ಸಂಪ್ರತಿ ಚರೇಷ್ಟಃ ಇದು ಸೂತ್ರಂ. ನಮ್ಮ ಚರಧಾತೋಃ ಟ ಪ್ರತ್ಯಯವಿಧಾಯಕಂ ಸೂತ್ರಂ. ಯಥಾ ಸಪ್ತಮ್ಯಂತೆ ಉಪದೆ ಕುರುಷು ಚರತಿ ಇತಿ ಕುರುಚರಃ. ಅತ್ರ ಟ ಪ್ರತ್ಯಯ ವಿಧೀಯತೆ. ಟ ಪ್ರತ್ಯಯ ಟಕಾರಸ್ಯ ಚುಟು ಇತಿ ಸೂತ್ರ ನಿಸ್ಸಂಜ್ಞಾ ತಸ್ಸೃವಿತಿ ಲೋಪಃ. ಏವಂಚ ಅಯಮಪಿ ಟಿತ್ ಭವತಿ ಇತಿ ಹೇತೋಃ ಬಹುದುಕ್ತರೀತ್ಯ ಟಿತ್ ಆದ್ಯವಯವೋ ಭವತಿ ಇತ್ಯುಕ್ತೆ ಚರಧಾತೋಃ ಆದ್ಯವಯವತ್ವೇನ ಅಯಂ ಪ್ರತ್ಯಯಃ ಪ್ರಾಪ್ನೋತಿ ಇತಿ ದೋಷಃ. ಏವಂ ಆತೋ ಅನುಪಸರ್ಗೇ ಕಃ. ನಮ್ಮ ಆಕಾರಾಂತಾದ್ ಧಾತು ಅನುಪಸರ್ಗೇ ಸುಪ್ಯುಪದೇ ಆಕಾರಾಂತಾದ್ ಧಾತೋಃ ಕ ಪ್ರತ್ಯಯಃ. ಯಥಾ ಗಾಂ ದದಾತಿ ಇತಿ ಗೋದಃ ಇತಿ. ಗೋ ಅಂ इति कर्मोपदपूर्वकात् दा इति आदन्तात् धातुः का इति प्रत्ययः भवति. सत्यं का प्रत्ययः भवति इत्युक्ते बहुलुक्तरीत्या का नाम कित् भवति. कित् नाम अन्तावयवो भवति इति हेतोः दा इत्यत्र अवयवत्वेन अयं क प्रत्ययः प्राप्नोति अन्तावयवत्वेन इत्येवं रीत्या टा इति यः प्रत्ययः टित् का इति प्रत्ययः कित् तत्रापि आद्यवयवत्वम् अन्तावयवत्वं च प्राप्नोति इति शङ्का कृता. तत्र समाधानमुक्तं परवचनात् सिद्धं. भोः चरेष्टः इति सूत्रेण विधीयमानः टा इति प्रत्ययः आदोनुपसर्गे कः इति सूत्रेण विधीयमानः का इति प्रत्ययः. अतः प्रत्ययः परश्च इत्यधिकारसूत्रद्वयं वर्तते. यः यः प्रत्ययः भवति सः सर्वदा पर एव भवति. अतः चरधातोः परत्वेनैव ट प्रत्ययः विधीयते. आकारान्तात् धातोः परत्वेनैव क प्रत्ययः विधीयते. न तु टित्वात् आद्यवयवः प्राप्नोति कित्वात् अन्तावयवः प्राप्नोति इति आक्षेपः अत्र भवितुं नार्हति इति समाधानमुक्तम्. तदुपरि वदति परवचनासिद्धमिति चेत् न अपवादत्वात्. परवचनासिद्धमिति चेत् तन्न किं कारणम् अपवादत्वात्. अपवादोऽयं योगः तद्यथा मिदचोन्त्यात् परः इत्येष योगः स्थाने योगत्वस्य प्रत्ययपरत्वस्य च अपवादः इति भाष्यकाराणां पङ्क्तयः. अयमर्थः भवति परश्च इति सूत्रेण बहुदुक्तरीत्या प्रत्ययः सर्वदापि पर एव भवति. सत्यं किन्तु परश्च इति सूत्रस्य अपवादभूतमिदं सूत्रम् आद्यन्तौ टकितौ इति. अत्र अयं दृष्टान्तं दर्शयति. यथा मिदचोन्त्यात् परः इति सूत्रम् अग्रे एव आयास्यते. इदं सूत्रं षष्ठी स्थाने योगा इति सूत्रानुसारेण प्राप्तस्य स्थानयोगत्वस्य अपवादः भवति. एवं प्रत्ययः परश्च इति सूत्रेण प्राप्तस्य परत्वस्य च अपवादः भवति. अतः मिदचोन्त्यात् परः इत्यपि आगमसम्बद्धमेव सूत्रं. तत्सूत्रं यथा प्रत्ययपरत्वस्य अपवादः एवं आद्यन्तौ टकितविद सूत्रमपि प्रकृते प्रत्ययपरत्वस्य अपवादः भवेदेव. अतएव मिद्विषये सः वदति नपुंसकस्य जलजः इति सूत्रेण विधीयमानः नुमागमः षष्ठी स्थाने इति सूत्रानुसारेण अङ्गस्य स्थाने न भवति किन्तु अन्त्यात् अचः परः भवति. एवं ऊर्ध्वादिभ्यः श्नम् इत्युक्तम्. अयं श्नं प्रत्ययः भौदुक्तरीत्या प्रत्ययः परसूत्रानुसारेण धातोः परत्वेन अयं श्नं प्रत्ययः स्यात्. किन्तु तथा न भवति. कथं तर्हि भवति? अन्त्यादचः परो भवति. अतः मिदचोन्त्यात् परः इति सूत्रम् ऊर्ध्वादिभ्यः श्नम् इत्यादौ परश्चैति सूत्रेण प्राप्तं प्रत्ययपरत्वं बाधित्वा यथा अवयवत्वं बोधयति तद्वत् प्रकृते
ट प्रत्ययः चरेष्ट इति सूत्रेण यथा ट प्रत्ययः एवं कप् प्रत्ययश्च आद्यन्तौटगितौ इति सूत्रानुसारेण प्रत्ययपरत्वस्य अपवादत्वे ट प्रत्ययः आद्यवयवः स्यात् कप् प्रत्ययः अन्तावयवः स्यात् इति पुनरपि आक्षेपः उक्तः। आक्षेपस्य पुनः निराकरणं विषम उपन्यासः। भवता यः दृष्टान्तः उक्तः मिदचोऽन्त्यात् परः इति सूत्रं यथा प्रत्ययपरत्वस्य अपवादो भवति तद्वत् इदमपि सूत्रं प्रत्ययपरत्वस्य अपवादत्वेन भवतु इति अयं दृष्टान्तः न युज्यते। कुतः? युक्तं यत्र यत् अनवकाशं मित्करणं स्थाने योगत्वं प्रत्ययपरत्वं च बाधते। इह तु पुनरुभयं सावकाशम्। कथमित्युक्ते भाष्यकाराः वदन्ति भोः तत्र सर्वत्रापि षष्ठीस्थानयोगिसूत्रमेव इति प्रवर्तेत, सर्वत्रापि प्रत्ययः परसूत्रमे प्रवर्तेत, तर्हि मित्करणं व्यर्थं स्यात्। अतः अनवकाशत्वात् निरवकाशत्वात् तत्र मिदचोऽन्त्यात् परः इति सूत्रं प्रत्ययपरत्वस्य अपवादः भवितुम् अर्हति। इह तु पुनः उभयं सावकाशं, नाम आद्यवयवत्वम् अन्यत्र सावकाशं, निरवकाशं नास्ति, अन्तावयवत्वमपि अन्यत्र सावकाशमेव। को अवकाशः, कुत्र सार्थक्यम् इति चेत् टित्करणस्य अयम् अवकाशः टितः ईकारो यथा स्यात्। कुरुचरः इत्यत्रैव पश्यामः, तत्र टित्वस्य अन्यत् प्रयोजनमस्ति। किं तत्? यथा कुरुषु चरति या स्त्री इत्यस्मिन् अर्थे कुरुचर इति ट प्रत्ययान्तो यदा भवति टिड्ढाणै द्वयस च दग्घनै मात्र च तयपुटकुठै कैक्वरपः इति सूत्रेण तत्र ङीप् प्रत्ययः विधीयते। ईकारः नाम ङीप्। तत्र गकारपकार्यणबन्धलोपे कुरुचर ई यस्येति च अकारलोपे कुरुचरी। एतावत् टित्वस्य सार्थक्यमत्र वर्तते। एवं कित्करणस्यापि अवकाशः अस्ति। किति इति आकारलोपो यथा स्यात्। तत्रैव पश्यामः, गोदः इत्यत्र गां ददाति इत्यस्मिन्नर्थे गो अम् इति कर्मोपदपूर्वकात् धातोः यदा आतोर्मुसर्गे सूत्रेण कप्रत्ययः कृतः, तस्य कप्रत्ययस्य कित्वमादाय आतोलोप इति सूत्रेण दा धातौ आकारस्य लोपः कृतः। एतावत् किं जातं? कित्वस्य सार्थक्यमस्ति, सावकाशत्वमस्ति, निरवकाशत्वे एव बाधकत्वम्। अत्र तु टित्वस्य कित्वस्य च सावकाशत्वमस्ति इति हेतोः अत्र अपवादत्वं वक्तुं न शक्यते इति सिद्धान्तिनः आशयः। पुनः अपवादत्वशङ्का। भोः प्रयोजनं नाम तद्वक्तव्यं यत् नियोगतः स्यात्। यदि च अयं नियोगतः परः स्यात् तत्रैव शङ्कते सः, तत्र तत्प्रयोजनं स्यात्। इदानीं चरेष्टः इति सूत्रेण टप्रत्ययः इति चरधातोः परत्वेन भवति चेत् तदानीं टिड्ढाणे इति सूत्रेण तत्र ङी प्रत्ययः सिद्ध्यति हेतोः तत्प्रयोजनमस्ति। नाम सावकाशत्वमेव, निर्वकाशत्वं नास्ति इति वक्तुं शक्यते। एवमेव गोदः कम्बलदः इत्यत्र कप्रत्ययः इति परः एव स्यात्, तदानीम् अस्य एकं प्रयोजनमस्ति। किं तत् प्रयोजनम् इत्युक्ते आतोलोप इति सूत्रेण आकारलोपसिद्धिः इति प्रयोजनं वक्तुं शक्येत। कदा? परत्वे सति। किन्तु तत् परत्वमेव कथम् इति पुनः शङ्का अवशिष्टा। टित्वाद् आद्यवयवत्वं कित्वाद् अन्तावयवत्वं स्यादेव, कुतो न खल्वेतत्? टित्करणाच्च परो भविष्यति इति न पुनः आदिः इति। टित्करणात् न अयं प्रत्ययः अस्ति परो भवति, किम् आदिः कुतो न भवति? एवं कित्करणात् परो भविष्यत्येव कथं न पुनः अन्तः इति, अन्तावयवः कुतः न भवति इति चेत् तत्र समाधानम् उच्यते। टितः खल्वप्येष परिहारः। भवदुक्तं शृणुमः। यत्र नास्ति सम्भवः यत् परश्च स्यात् आदिश्च कितस्तु अपरिहारः, अस्ति सम्भवः यत् परश्च स्यात् अन्तश्च, तत्र को दोषः? उपसर्गे घोः किः आद्योः प्रध्योः नोङ् धात्वोः इति प्रतिषेधः प्राप्नोति इति भाष्यम्।
एवमाशयः टिद्विषये परत्वे आद्यवयवत्वे वा नास्ति कश्चन दोषः किद्विषये तु अस्ति दोषः कथमित्युक्ते कुत्र दोषः इत्युक्ते आद्योः प्रध्योः इत्यत्र अत्र एवं प्रक्रिया आङ् उपसर्गपूर्वकात् डुधाय् धारणपोषण इत्यस्मात् धातोः उपसर्गे घोः इति सूत्रेण कि प्रत्ययः क्रियते कि प्रत्यये ककारस्य इत्संज्ञा आधा न उपसर्गे घोः इत्युक्ते धा धातुः दादा घ्वदाव इति सूत्रेण घुसंज्ञको अस्ति इति तथा च आधा इति स्थिते कि प्रत्ययः किदस्ति इति हेतोः आतो लोप इति सूत्रेण आकारस्य लोपे आध इ योजने आधि तत्र षष्ठी द्विवचने वा सप्तमी द्विवचने वा आधि ओस् एवं प्रधि ओस् प्र उपसर्गः इत्यवस्थायाम् इको यणचि सूत्रेण इकारस्त्रिणादेशे यकारे आध्योस् प्रध्योस् वृत्ते सर्गे च आध्योः प्रध्योः इति भवति अत्र भौदुक्तरीत्या कित् यदि अन्तावयवः इत्युच्यते चेत् अत्रापि कि प्रत्ययः अत्र अन्तावयवत्वे नाम धाधातोः अवयवः अयं भवति इत्युक्ते आकारस्य अत्र लोपे अयं यः इकारः कि प्रत्ययः अयमपि धात्ववयवः इत्युक्ते तर्हि नोङ् धात्वोः इति सूत्रं नाम ऊङ् अथवा धातु संबंधीयः यण् ऊङ् संबंधीयः ऊकारः धातु संबंधीयः यण् तत्र ओस् ततः परत्वेन विद्यमानस्य ओसः उदात्तत्व निषेधः उक्ते यथा सुभ्वे इति रूपम् अत्रापि एवमेव सुभू ए ङे प्रत्यये कृते सुभ्वे अत्र किं जातम् ऊकारस्य स्थाने धात्वयवः अयं यण् वकारः अस्ति इति हेतोः ततः परस्य एकारस्य नोङ् धात्वोः अत्र नोङ् धात्वोः धात्वयोत्वेन तत्र उदात्तनिषेधः यथा उक्तः तद्रीत्या अत्रापि नाम आद्योः प्रध्योः इत्यत्रापि ओस् प्रत्ययस्य उदात्तनिषेधः स्यात् इति पुनः तत्र दोषः उक्तः टिद्विषयेपि अपरिहारः भोः किद्विषये अपरिहारः इति भवोक्ता उक्तं टिद्विषये अपरिहारः स्यादेव अयं टित्करणादादिः न पुनः परः क्वतर्हि इदानीमिदं स्यात् टितः ईकारो भवति अतः भवता टित्वसामर्थ्यात् ङि भवति न यत्र टित्वं कित्वम् इति उभयवान् धर्मद्वयं वर्तते तत्र इदं चरितार्थं भवति टित् प्रत्ययनिमित्तकस्य ङीपः कुत्र प्रवृत्तिः इति चेत् यत्र प्रत्यये टित्वं कित्वं चेदुभयं लभ्यते यथा गापोष्टक् अत्र टक् प्रत्ययः अस्ति एकस्मिन्नेव प्रत्यये टित्वं कित्वं उभयं वर्तते यथा साम गी इति गापोष्टक् साम गायति इत्यस्मिन् अर्थे टक् प्रत्यये कृते तत्र टित्वात् ङीपि सामगी एवं सुरां पिबति इति सुरापि ततश्च एतावत् किं जातं पुनः आक्षेपः अवशिष्टः चरेष्टः इति सूत्रेण विधीयमानः टप् प्रत्ययः आद्यवयवः स्यादेव एवञ्च किति टिति च प्रत्ययेपि आद्यन्तावयत्वं प्राप्नोति इति दोष एव पुनः आक्षेपस्य इदानीं समाधानं सिद्धन्तु षष्ट्यधिकारे वचनात् सिद्धमेतत् कथं षष्ट्यधिकारे वचनात् षष्ट्यधिकारे अयं योगः कर्तव्यः आद्यन्तौ टकितौ षष्ठी निर्दिष्टस्य इति नाम षष्ठीस्थाने योग इति सूत्रस्य यत्र सम्भवो अस्ति नाम वस्तुतः तस्मात् सूत्रात् अत्र षष्ठीपदम् अपकृष्यते तथा च यत्र षष्ठीस्थाने सूत्रस्य प्रवृत्तिः तत्रैव इदमिति हेतोः प्रत्ययविधौ तु चरेष्ठः अतोनुपसर्गेकः इत्यत्र पञ्चम्यन्तत्वमेव दृश्यते इति हेतोः अत्र दोषः नास्ति इति आद्यन्तयोर्वा षष्ठ्यर्थत्वात् तदभावे असंप्रत्ययः किञ्च अन्यदपि समाधानं यत्र आद्यवयः अन्त इति अन्यदपि समाधानम् उक्तं पुनः आक्षेपः समाधानं युक्तं पुनः यच्छब्दनिमित्तको नाम अर्थः स्यात् न अर्थनिमित्तकेन नाम शब्देन भवितव्यम् अर्थनिमित्तक एव शब्दः नाम अर्थम् आदाय निमित्तत्वेन आदाय शब्दः प्रवर्तते वा
ಶಬ್ದಂ ನಿಮಿತ್ತತ್ವೇನ ಆದಾಯವ ಅರ್ಥನಿಮಿತ್ತಕ ಏವ ಶಬ್ದಃ ತತ್ಕಥಂ ಆದ್ಯಂತೌ ಷಷ್ಠ್ಯರ್ಥೌ ನ ಚಾತ್ರ ಷಷ್ಠೀಂ ಪಶ್ಯಾಮಃ ತೇನ ಮನ್ಯಾಮಹೇ ಆದ್ಯಂತಾವೇವ ನಸ್ತಃ ತಯೋರಭಾವೇ ಷಷ್ಠ್ಯಪಿ ನ ಭವತಿ ಇತಿ. ಅತಃ ಅರ್ಥಪ್ರತಿಪಾದನಾಯ ಶಬ್ದಃ ಟ ಕ ಪ್ರತ್ಯಯವಿಧಾಯಕೆ ನಮಚರೇಷ್ಠ ಇತಿ ಸೂತ್ರೇವ ಆದರ್ಭಸರ್ಗ್ಯಕ ಇತಿ ಸೂತ್ರೇವ ಷಷ್ಠ್ಯರ್ಥಃ ನಾಸ್ತಿ. ಅತಃ ನ ಷಷ್ಠಿ. ಷಷ್ಠ್ಯರ್ಥಃ ಅಸ್ತಿ ಚೇತ್ ಷಷ್ಠಿ ಭವೇತ್. ನುಡ್ವಿಧೌ ಹ್ರಸ್ವನದ್ಯಾಮುನುಡಿತ್ಯತ್ರ ತುಗ್ವಿಧೌ ಛೇಚ ಇತ್ಯತ್ರ ಚ ಷಷ್ಠಿ ಶ್ರೂಯತೆ ಇತಿ ಹೇತೋಃ ತತ್ರ ಆದ್ಯಂತೌ ಅರ್ಥೌ ಪ್ರತೀಯೇತೆ ತತ್ರ ಇದಂ ಸೂತ್ರಂ ಪ್ರವರ್ತತೆ ಇತಿ. ಏತಾವತಾ ಅಸ್ಮಿನ್ ಪಾಠೆ ವಿಚಾರಿತಾಃ ಅಂಶಾಃ ಏವಂ ಸಂತಿ. ಆಗಮಶಬ್ದ ನಿರ್ವಚನಂ ಆದ್ಯಂತೌ ಟಗತೌ ಇದು ಸಮಾಸ ನಿರ್ದೇಶೇ ಸತಿ ಕಃ ಆದಿಃ ಕಃ ಅಂತಃ ಇದು ಕಥಂ ಜ್ಞಾಯತೆ ಇತಿ ಶಂಕಾ ತಸ್ಯಾಃ ಶಂಕಾಯಾಃ ಸಮಾಧಾನಂ. ಆಗಮ ವಿಧಾನೇನ ಶಬ್ದನಿತ್ಯತ್ವ ಭಂಗಃ ಇತಿ ಆಕ್ಷೇಪಃ ತಸ್ಯ ಆಕ್ಷೇಪಸ್ಯ ಪರಿಹಾರಃ. ಏವಂ ಆದೇಶೇಷು ಇವ ಆಗಮೇ ಬುದ್ಧಿವಿಪರಿಣಾಮಃ ಇತಿ ಪ್ರತಿಪಾದನಂ ಪ್ರತ್ಯಯವಿಧಾವಪಿ ಪ್ರಕೃತಸೂತ್ರ ಪ್ರವೃತ್ತಿ ಶಂಕಾ ತದ್ವಾರಣಂ ಷಷ್ಠ್ಯಂತಸ್ಥಲೆ ಏವ ಇದಂ ಸೂತ್ರಂ ಪ್ರವರ್ತತೆ ಇತಿ ನಿರ್ಣಯಃ. ಇತ್ಯೇತಾವಂತಹ ಅಂಶಾಃ ಅತ್ರ ವಿಸ್ತರೇಣ ವಿಚಾರಿತಾಃ ಇತಿ ಶಂ.